श्रीमान श्रीमदाः यजमानस्य गोत्रोद्भवस्य नामधेयस्य पेद्दि सुदर्शन रेड्डी नामधेयस्य संपूर्ण आयुरारोग्य प्राप्त्यर्थम् अपमृत्युदोषपीडपरिहारार्थम् कोण्डगट्टाञ्जनेयस्वामी अनुग्रहप्रसाद सिद्ध्यर्थम् शरीरोत्पन्नमानस्य समस्त रोग निवारणद्वारा संपूर्ण आयुरारोग्य प्राप्त्यर्थम् आञ्जनेय स्वामी देवता प्रीत्यर्थम् यजमानस्याः चिंतित मनोरथ बल सिद्ध्यर्थम् यथाशक्ति कोण्डगट्टाञ्जनेय स्वामिनः आरति नारिकेल अर्चन पूजनं च करिष्ये। ओम तत्संज्ञोरावणीमहे दातुं यज्ञाय दातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओष्ठं जगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। सिद्धिरस्तु సంపూర్ణ కరుణాకటాక్ష సిద్ధిరస్తు। ఈ అక్షంతలు వారికి అందరికీ చేయండి. గ్రామాలకు చంద్రం ఇస్తున్నాను. ఈ బొట్టు వారికి పెట్టే ప్రయత్నం చేయండి. आंजनेय स्वामी दंडम आरोग्यं दावेन श्रीमान श्रीमदाः यजमानस्य गोत्रोद्भवस्य नामधेयस्य पेद्दि सुदर्शन रेड्डी नामधेयस्य संपूर्ण आयुरारोग्य प्राप्त्यर्थम् अपमृत्युदोषपीडपरिहारार्थम् कोण्डगट्टाञ्जनेयस्वामी अनुग्रहप्रसाद सिद्ध्यर्थम् शरीरोत्पन्नमानस्य समस्त रोग निवारणद्वारा संपूर्ण आयुरारोग्य प्राप्त्यर्थम् आञ्जनेय स्वामी देवता प्रीत्यर्थम् यजमानस्याः चिंतित मनोरथ बल सिद्ध्यर्थम् यथाशक्ति कोण्डगट्टाञ्जनेय स्वामिनः आरति नारिकेल अर्चन पूजनं च करिष्ये। ओम तत्संज्ञोरावणीमहे दातुं यज्ञाय दातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओष्ठं जगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। सिद्धिरस्तु సంపూర్ణ కరుణాకటాక్ష సిద్ధిరస్తు। ఈ అక్షంతలు వారికి అందరికీ చేయండి. గ్రామాలకు చంద్రం ఇస్తున్నాను. ఈ బొట్టు వారికి పెట్టే ప్రయత్నం చేయండి. आंजनेय स्वामी दंडम आरोग्यं दावेन తీసుకోవాలి.